स्वपरं गुरुं च नमस्कृत्य इदानीं ग्रन्थकारः स्वकीय सामर्थ्यं दर्शयति। कस्मिन् विषये? एतस्य ग्रन्थस्य रचनायां। अतः इदानीं परमगुरोः नमस्कारं कृत्वा स्वगुरुम् एषः ग्रन्थकारः नमस्करोति। अतः गुरुविषये नमस्कारात्मकम् इदं मङ्गलाचरणमस्ति। श्रीमद्वेङ्कटनाथाख्यान् वेलाङ्गुडि निवासिनः जगद्गुरून् अहं वन्दे सर्वतन्त्रप्रवर्तकान्। है ना कि अहं नाम अहं ग्रन्थकारः धर्मराजा अध्वरीन्द्रः अहं वन्दे वन्दनां करोमि। कान् अहं वन्दे? अहं जगद्गुरून् वन्दे। है ना, अहं जगद्गुरून् वन्दे। है ना, किं नाम अस्ति तेषां जगद्गुरूणां? श्रीमद्वेङ्कटनाथाख्याः ते सन्ति। अतः तान् श्रीमद्वेङ्कटनाथाख्यान् जगद्गुरून् अहं वन्दे। कीदृशान् जगद्गुरून् अहं वन्दे? वेलाङ्गुडि निवासिनः। वेलाङ्गुडि इति कश्चन ग्रामविशेषः वर्तते। तस्मिन् ग्रामे ये वसन्ति, वेलाङ्गुडि निवासिनः ये सन्ति, तान् वेलाङ्गुडि निवासिनः द्वितीया बहुवचनं, तान् जगद्गुरून् अहं वन्दे। ते कीदृशाः सन्ति? पुनः कीदृशान् जगद्गुरून् अहं वन्दे? सर्वतन्त्रप्रवर्तकान्। सर्वतन्त्रप्रवर्तकान्, तन्त्रं नाम शास्त्रं, नाम सर्वशास्त्रप्रवर्तकान् इत्युक्ते अनेन एषः ग्रन्थकारः किं द्योतयति कि मम यः गुरुः वर्तते सः सर्वशास्त्रविशारदः अस्ति। तस्य गुरोः अथवा तेषां गुरूणां सर्वेषु न्यायव्याकरणमीमांसादि सर्वेषु शास्त्रेषु गतिः वर्तते। अतः तान् सर्वतन्त्रप्रवर्तकान् वेलाङ्गुडि निवासिनः श्रीमद्वेङ्कटनाथाख्यान् जगद्गुरून् अहं वन्दे इति अन्वयः अत्र अस्ति। अतः ग्रन्थकारेण प्रथमेन मङ्गलाचरणेन तु परमात्मनः कृते नमस्कारः कृतः। तत्र परमात्मनः स्वरूपलक्षणं तटस्थलक्षणं च उक्तं। द्वितीयेन मङ्गलाचरणेन स्वपरं गुरून् एषः ग्रन्थकारः नमस्कारं कृतवान्। तृतीयमङ्गलाचरणेन अत्र विद्यागुरोः कृते मङ्गलाचरणं कृतवान्, तत्र नमस्कारं कृतवान्। एवं रूपेण अत्र मङ्गलाचरणं कृत्वा इदानीं चतुर्थपद्येन ग्रन्थकारः स्वसामर्थ्यप्रदर्शनं करोति। येन चिन्तामणो टीका दशटीका विभञ्जनी तरकचूडामणिर्नाम कृता विद्वन् मनोरमा। येन नाम येन अग्रे पंचमे श्लोके धर्मराजाध्वरीन्द्रेण इति पदेन एषः येन इति पदं सम्बध्यते। अतः येन इत्युक्ते अग्रे वक्ष्यमाण धर्मराजाध्वरीन्द्रेण कि येन धर्मराजाध्वरीन्द्रेण चिन्तामणौ, चिन्तामणि इति कश्चन ग्रन्थः वर्तते। है ना, मिथिलायाः कश्चन प्रसिद्धः नैयायिकः, है ना, सः अस्ति गङ्गेशोपाध्यायः। है ना, तेन गङ्गेशोपाध्यायेन नव्यन्यायशास्त्रविषयकः कश्चन तत्त्वचिन्तामणि इत्याख्यः कश्चन ग्रन्थः व्यरचि। अतः तस्यां तत्त्वचिन्तामणौ टीका, है ना, एका टीका लिखिता। केन? धर्मराजा अध्वरीन्द्रेण टीका लिखिता। सा टीका कीदृशी वर्तते? टीकायाः वैशिष्ट्यं किम् अस्ति? दशटीका विभञ्जनी। दशटीका विभञ्जनी इत्युक्ते तत्त्वचिन्तामण्याः उपरि याः प्रसिद्धाः दशटीकाः सन्ति तासां दशानाम् अपि टीकानां खण्डनं कर्त्री एका टीका लिखिता। केन? धर्मराजाध्वरीन्द्रेण। किं नाम अस्ति तस्याः टीकायाः? तर्कचूडामणिर्नाम। तर्कचूडामणिः इत्याख्या टीका लिखिता। अतः तर्कचूडामणिर्नाम
कृता, तरकचूडामणि नाम टीका कृता, नाम टीका रचिता, धर्मराजा धुरीन्द्रेण रचिता। इदानीं टीका तु लिखिता अस्ति न, इत्युक्ते ग्रन्थकारः किम् अत्र वक्तुम् इच्छति, तर्हि तस्य विवक्षा एवम् अस्ति कि अयं यः वेदान्तपरिभाषाख्यः ग्रन्थः वर्तते तस्मिन् ग्रन्थे न्यायदर्शनस्य बहूनां सिद्धान्तानां खण्डनमस्ति। अतः यस्य दर्शनस्य खण्डनं करणीयमस्ति तस्य दर्शनस्य सिद्धान्तः कः, तस्य ज्ञानम् आदौ अपेक्षते। अतः एषः ग्रन्थकारः एवं द्योतयति कि मयि नव्यन्याय अथवा न्यायदर्शनस्य ज्ञानं विद्यते, अहं न्यायदर्शनज्ञानवान् अस्मि, यतोहि मया तत्त्वचिन्तामणि नव्यन्यायस्य यः मूलः ग्रन्थः वर्तते अथवा उद्गमग्रन्थः वर्तते, तस्य ग्रन्थस्य याः 10 टीकाः सन्ति तासां टीकानां खण्डनं मया कृतमस्ति। अतः मम तत्र अवश्यं न्यायदर्शने के सिद्धान्ताः सन्ति तेषां मयि ज्ञानं वर्तते। अतः तेषां प्रमाणपूर्वकं युक्तिपूर्वकं यथा यथम् अहं खण्डनं कर्तुं शक्नोमि इति एषः ग्रन्थकारः अत्र सूचयितुम् इच्छति। अपि च एषा या टीका लिखिता वर्तते सा टीका कीदृशी वर्तते पुनः, विद्वन्मनोरमा कि मया या टीका लिखिता वर्तते सा टीका विद्वत्सु अत्यन्तं प्रशंसिता वर्तते, विदुषां मनः रञ्जयति, विद्वन्मनोरमा इयं टीका वर्तते। अतः स्वस्य स्वस्मिन् ग्रन्थनिर्माणयोग्यता अस्ति इति एषः ग्रन्थकारः अत्र सूचितवान्। इदानीम् अग्रे वदति, ब्रह्मबोधाय मन्दानां वेदान्तार्थावलम्बनी धर्मराजाध्वरीन्द्रेण परिभाषा वितन्यते। पश्यतु न, धर्मराजाध्वरीन्द्रेण किं क्रियते, परिभाषा नाम वेदान्तपरिभाषा वितन्यते विरच्यते इति। तर्हि इयं या धर्मराजाध्वरीन्द्रेण परिभाषा विरच्यते सा परिभाषा कीदृशी वर्तते, वेदान्तार्थावलम्बनी नाम वेदान्तानां यः अर्थः अस्ति तस्यैव अर्थस्य इयम् अवलम्बनी वर्तते, अनुसरणं करोति। उपनिषत्सु ब्रह्मसूत्रेषु भाष्येषु पंचपादिका वा वार्तिकादि ग्रंथेषु ये वेदांत सिद्धांताः प्रतिपादिताः सन्ति, यः वेदान्तार्थः प्रतिपादितः अस्ति तमेव वेदान्तार्थम् इयं वेदान्तपरिभाषा अनुसरति। अतः वेदान्तार्थावलम्बनी इयं वेदान्तपरिभाषा अस्ति। अतः एतादृशी या वेदान्तार्थावलम्बनी परिभाषा नाम वेदान्तपरिभाषा अस्ति सा धर्मराजाध्वरीन्द्रेण वितन्यते। कीदृशेन धर्मराजाध्वरीन्द्रेण वितन्यते, तर्हि पूर्वोक्तश्लोके यानि विशेषणानि उक्तानि सन्ति कि येन चिन्तामणो 10 टीका विभञ्जनी टीका तरकचूडामणि नाम विद्वन्मनोरमा टीका कृता, तेनेव धर्मराजाध्वरीन्द्रेण वेदान्तार्थावलम्बनी परिभाषा वितन्यते। एवं रूपेण ग्रन्थारम्भस्य प्रतिज्ञा। तर्हि पुनः प्रश्नः भवति, इदानीं वेदान्तस्य यः अर्थः अस्ति तम् अर्थं बोधयितुम् इयं वेदान्तपरिभाषा वितन्यते, किन्तु किं वेदान्तस्य अर्थं बोधयितुम् इदानीम् इतः पूर्वं ये ग्रन्थाः आसन् किं तेषु ग्रन्थेषु कुत्रचित् न्यूनता अस्ति वा? अतः तैः ग्रन्थैः यः अर्थः न बोधितः सः अनेन ग्रन्थेन बोध्यते इति अस्ति वा? कदाचित् ब्रह्म उपनिषत्सु वेदान्तः बोधितः अस्ति, किन्तु उपनिषत्सु काचित् न्यूनता वर्तते, काचित् क्षतिः वर्तते वा? ब्रह्मसूत्रेषु वा भाष्येषु वा वार्तिकग्रन्थेषु वा अन्यप्रकरणग्रन्थेषु वेदान्तः बोधितः अस्ति,
तर्हि किमपि तत्र न्यूनता अस्ति वा? तर्हि न न्यूनता नास्ति, है न? अपि तु ब्रह्मबोधाय मन्दानां वेदान्तपरिभाषायाः प्रयोजनं किम् अस्ति? तर्हि ब्रह्मबोधाय मन्दानाम् इत्युक्ते ये अत्यन्तं बुद्धिमन्तः अधिकारिणः भवन्ति, उत्तमाः अधिकारिणः भवन्ति, ते तु उत्तमाः अधिकारिणः स्वयमेव उपनिषद अध्ययनद्वारा, भाष्य अध्ययनद्वारा, खण्डन खण्ड खाद्य वाचित सुखी इत्यादि प्रकरण ग्रन्थानाम् अध्ययनद्वारा स्वयमेव वेदान्तस्य अर्थं ज्ञास्यन्ति। ये उत्तमाः अधिकारिणः सन्ति। अनन्तरं ये मध्यमाः अधिकारिणः सन्ति, ते उपनिषदाम् अर्थं भाष्यादि सहयोगेन उपनिषदाम् अर्थं ज्ञास्यन्ति। किन्तु ये अत्यन्तं मन्दाः अधिकारिणः सन्ति, अत्यन्तम् अलसाः अधिकारिणः सन्ति, है न? तेषां तु इदानीम् उपनिषद अध्ययने प्रवृत्तिरेव न भवति, यतोहि उपनिषद अध्ययनम् इत्युक्ते अत्यन्तं कठिनम् अस्ति। अतः उपनिषदाम् अध्ययनम् अत्यन्तं कठिनम् अस्ति। अपि च सूत्रभाष्यग्रन्थादीनामपि अत्यन्तं कठिनम् अस्ति। अतः कठिनग्रन्थेषु बहूनां जनानां प्रवृत्तिः न भवति। केचन किं कुर्वन्ति, ओ अयं विषयः अथवा अयं ग्रन्थः कठिनः अस्ति, तर्हि मास्तु न पठामः, यत् सरलमस्ति तत् पठामः, है न? अतः यत्र सारल्यम् अस्ति तत्र जनानां प्रवृत्तिः भवति। इदानीं वेदान्तो नाम उपनिषत् प्रमाणं, गतदिवसे यथा अस्माभिः पठितं। तर्हि उपनिषद अध्ययनं तु साक्षात् मन्त्राणाम् अध्ययनम् अत्यन्तं क्लिष्टकरम् अस्ति। भाष्यस्य सहायं विना कदाचित् साक्षात् उपनिषदाम् अर्थः कः यथा यथं सामान्यतया ज्ञातुं न शक्यते। अतः किं करणीयं कि ये तादृशाः मन्दाः अधिकारिणः सन्ति, तेषां कृते कश्चन लघुग्रन्थः भवेत्। यस्मिन् लघुग्रन्थे वेदान्तस्य ये विषयाः सन्ति, तेषां सर्वेषामपि विषयाणां निरूपणं भवेत्। अतः तादृशमन्दानां ब्रह्मबोधाय, है न? ब्रह्म किम् अस्ति, ब्रह्मणः ज्ञानं केन प्रमाणेन भवति, ब्रह्मणः ज्ञानस्य फलं किम् अस्ति, एतत् सर्वमपि बोधाय मया नाम धर्मराजाध्वरीन्द्रेण वेदान्तार्थावलम्बनी परिभाषा वितन्यते इति अत्र ग्रन्थकारेण ग्रन्थारम्भस्य प्रतिज्ञा कृता अस्ति, है न? यथा सर्वत्र प्रायः ग्रन्थारम्भस्य प्रतिज्ञा ग्रन्थकारेण ग्रन्थादौ क्रियते। यथा वेदान्तसारे अपि गुरूनाराध्य वेदान्तसारं वक्ष्ये यथामति, कि अहं वेदान्तसारं वक्ष्ये यथामति इति ग्रन्थारम्भस्य प्रतिज्ञां कृतवान्। अत्रापि धर्मराजाध्वरीन्द्रेण परिभाषा वितन्यते इति ग्रन्थारम्भस्य प्रतिज्ञा अस्ति। इदानीं यत् प्रतिज्ञातं तत् अवश्यं क्रियते विद्वद्भिः। अनन्तरम् अयं यः वेदान्तपरिभाषा ग्रन्थः वर्तते, कस्य दर्शनस्य ग्रन्थः वर्तते? वेदान्तदर्शनस्य। तर्हि वेदान्तदर्शनेन सह एतस्य ग्रन्थस्य सङ्गतिः भवेत्। अतः वेदान्तदर्शनेन सह एतस्य ग्रन्थस्य सङ्गतिं दर्शयितुं प्रथमतः एषः ग्रन्थकारः एतस्य ग्रन्थस्य प्रतिपाद्यः विषयः कः तं विषयं वदति। पश्यतु, मङ्गलाचरणे, अन्तिमे मङ्गलाचरणे अनुबन्धचतुष्टये एतस्य ग्रन्थस्य अधिकारी कः? अधिकारी उक्तः कि ब्रह्मबोधाय मन्दानां, कि ये मन्दाः जनाः सन्ति, ये अलसाः जनाः सन्ति, ये अत्यन्तं परिश्रमं कर्तुं न अर्हन्ति, कर्तुं नेच्छन्ति, तादृशजनानां कृते ब्रह्मबोधाय इयं वेदान्तपरिभाषा विरच्यते। अतः अधिकारी ज्ञानं जातं। ततः परम् अनुबन्धचतुष्टये किम् आगच्छति? विषयः, अधिकारी विषयः। तर्हि ग्रन्थस्य विषयः कः? विषयस्य ज्ञानमपि भवेत्। अतः इदानीं ग्रन्थकारः एतस्य ग्रन्थस्य विषयः कः तं विषयमत्र निरूपयति। चत्वारः पुरुषार्थाः सन्ति। के ते? धर्म, अर्थ, काम, मोक्षः इति। अतः धर्मार्थकाममोक्षाख्येषु धर्मो नाम वेदविहितं यत् कर्म वर्तते तत् धर्म इति पदेन उच्यते। अतः धर्मः। अनन्तरम् अर्थ, अर्थो नाम विषयः, अर्थो नाम
विषयः, यथा धनम् अस्ति न, भोजनं करणीयं तर्हि बुभुक्षा अस्ति, तर्हि पुरतः भोजनम् अस्ति, तर्हि भोजनम् अर्थः अस्ति। पिपासा अस्ति तर्हि मधुरं जलम् अस्ति, शीतलं जलम् अस्ति, तर्हि तत् जलम् अर्थः अस्ति। अतः धर्म अर्थ काम, काम इत्युक्ते अर्थः अस्ति, तम् अर्थं भोक्तुम् इच्छापि भवेत्, सामर्थ्यमपि भवेत्, है न। कश्चन अस्ति, है न, तादृशः पश्यतु, धनिकः अस्ति, तस्य सविधे प्रभूतं धनम् अस्ति, धनम् अस्ति, तर्हि धनेन तस्य सविधे बहु स्वादिष्टं भोजनमपि अस्ति, भोजनस्य इच्छापि अस्ति, किन्तु अत्यन्तं वृद्धः अस्ति, सामर्थ्यं नास्ति। अतः कामः इत्युक्ते अत्र इदानीं सामर्थ्यं नास्ति, है ना। वैद्यः निराकरणं कृतवान, है ना, एक भी रसगुल्ला खा लिया तो देख लेना यमराज के सहोदर हो जाएंगे आप, इतनी शुगर आपकी बढ़ी हुई है, किंतु फिर भी उसके मन में बहुत इच्छा है, अरे मैं खाऊं तथा। अतः धर्मः अर्थः कामः अनन्तरं मोक्षः, इमे चत्वारः पुरुषार्थाः सन्ति। धर्म इत्युक्ते वेद विहित यत्किमपि कर्म वर्तते, यागादि कर्म तद्धर्म इति पदेन उच्यते, है ना। अतः यज्ञ यागादि तत्सर्वं धर्म इति अस्ति, है ना। नित्य नैमित्तिक नाम नित्य संध्यावन्दनादिकं सर्वं धर्म अस्ति। अतः धर्म अर्थ काम मोक्षाख्येषु चतुर्विध पुरुषार्थेषु मोक्षः परम पुरुषार्थः अस्ति। पश्यतु, इमे चत्वारः पुरुषार्थाः सन्ति, किन्तु परम पुरुषार्थः एक एव अस्ति। परमत्वम् इत्युक्ते श्रेष्ठत्वं। श्रेष्ठत्वं कुत्र अस्ति, कस्मिन् पुरुषार्थे अस्ति? मोक्षे, है न। मोक्षः परम पुरुषार्थः अस्ति इति ग्रन्थकारेण उक्तं। तर्हि प्रश्नः अस्ति, मोक्षे तादृशं किं वैशिष्ट्यम् अस्ति येन मोक्षः परम पुरुषार्थः अस्ति, अन्ये ये त्रयः पुरुषार्थाः सन्ति धर्मार्थकामः, ते केवलं पुरुषार्थाः सन्ति, परम पुरुषार्थाः न सन्ति इति प्रश्नः भवति किल। अतः ग्रन्थकारः आदौ एतद् वैशिष्ट्यं वदति, न स पुनरावर्तते, है न। स इत्युक्ते छान्दोग्योपनिषदि एषः मन्त्रः आगतः अस्ति। तत्र स इत्युक्ते सः ब्रह्मज्ञानी, ब्रह्मवित्, आत्मवित् इत्युक्ते आत्मज्ञानी। न पुनरावर्तते, पुनः संसारं प्रति न आगच्छति इत्युक्ते संसारे पुनः तस्य जन्म मरणादिकं न भवति, सः मुक्तः भवति। कुतः? ब्रह्मज्ञानात्। सः आत्मज्ञानं ब्रह्मज्ञानं प्राप्तवान्, अतः सः एतस्मिन् संसारे पुनः न आवर्तते, पुनः न आगच्छति इति, तस्य संसारे जन्म न भवति इति श्रुत्या। इति इयं श्रुतिः वर्तते। इति श्रुत्या किम् अवगम्यते? तस्य कस्य? मोक्षस्य। तस्य इति सर्वनाम अस्ति, तर्हि सर्वनाम पूर्वस्य परामर्शकः भवति, न। पूर्वं किम् आगतं? मोक्षः आगतः किल। अतः इयं या श्रुतिः वर्तते सा श्रुतिः किं वदति? मोक्षस्य नित्यत्वं वदति, कि एकवारं यदि ब्रह्मज्ञानात् मोक्षः प्राप्तः तर्हि तादृशस्य आत्मज्ञानिनः पुनः संसारे जन्म न भवति। नाम एकवारं मोक्षः प्राप्तः तर्हि पुनः जन्म न भवति इति का वदति? एषा श्रुतिः वदति। अतः अनया श्रुत्या किम् अवगम्यते? मोक्षस्य नित्यत्वम् अवगम्यते। अवगतम् एतावता? इदानीं प्रश्नः वर्तते, इयं या श्रुतिः वर्तते अनया श्रुत्या मोक्षः नित्यः अस्ति इति अवगम्यते, किन्तु धर्मः अर्थः कामश्च एते त्रयः पुरुषार्थाः अनित्याः सन्ति इति तु अनया श्रुत्या नोक्तं। तर्हि कथं धर्मार्थकामाः नित्याः न सन्ति इति भवद्भिः कथं वक्तुं शक्यते? तर्हि ग्रन्थकारः वदति, पश्यतु, इतरेषां त्रयाणां केषां? धर्मार्थकामानां त्रयाणां प्रत्यक्षेण इत्युक्ते प्रत्यक्षप्रमाणेन, धर्मार्थ धर्मादि त्रयाणां परमपुरुषार्थत्वं नास्ति इति कथं ज्ञायते? तदुच्यते प्रत्यक्षेणैव ज्ञायते, इत्युक्ते प्रत्यक्षप्रमाणेन ज्ञायते।
कथं प्रत्यक्षप्रमाणेन ज्ञायते तदुच्यते। तद् नाम एवं कर्तुं शक्यते। अत्र ग्रन्थे तद् न उक्तं कि धर्मः कामः अर्थः इमे त्रयः पुरुषार्थाः नित्याः न सन्ति। नित्याः न सन्ति इत्युक्ते अनित्याः सन्ति। तर्हि अनित्यत्वं कथम् अवगम्यते? तर्हि ग्रन्थकारेण उक्तं प्रत्यक्षेण अवगम्यते। कथं प्रत्यक्षेण? तर्हि एवम् अस्माभिः विचारणीयं। धर्मस्य प्राप्तिः कथं भवति? कयाचित् क्रियाद्वारा भवति। यदि कापि क्रिया क्रियते, यागादि क्रिया क्रियते, तर्हि धर्मस्य प्राप्तिः भवति। इत्युक्ते धर्मः यः वर्तते सः कृतकः अस्ति। कृतकः इत्युक्ते क्रियाद्वारा उत्पन्नः अस्ति। क्रिया यदि यागादि क्रिया क्रियते धर्मस्य उत्पत्तिः भवति, यागादि क्रिया न क्रियते धर्मस्य उत्पत्तिः न भवति। तद्वदेव अर्थस्यापि वर्तते कामस्यापि वर्तते। क्रिया क्रियते तर्हि अर्थस्य उत्पत्तिः भवति, कामस्य उत्पत्तिः भवति। क्रिया यदा नष्टा भवति तदा अर्थस्य कामस्य च नाशः भवति। इत्युक्ते इमे ये धर्मादि त्रयाः पुरुषार्थाः सन्ति ते कृतकाः सन्ति। कृतकाः इत्युक्ते क्रियाद्वारा जन्याः सन्ति, क्रियाद्वारा उत्पद्यन्ते। इदानीम् एकं सामान्यम् अनुमानम् अस्माभिः कर्तुं शक्यते। यत् कृतकं तत् अनित्यं। किम् अनुमानं? एषा व्याप्तिः अस्ति। यत् कृतकं तद् अनित्यं भवितुमर्हति व्याप्ति। यत् कृतकं यत् क्रियाद्वारा उत्पद्यते तद् ध्रुवम् अनित्यमेव भवति, नित्यं न भवति। चिन्तयतु, क्रियाद्वारा यत् प्राप्यते तद् नित्यम् अस्ति। तादृशं किमपि नास्ति। यत् क्रियाद्वारा प्राप्तं तद् अवश्यम् अनित्यमेव अस्ति, नित्यं न भवितुमर्हति। तर्हि धर्मस्य प्राप्तिः, अर्थस्य प्राप्तिः, कामस्य च प्राप्तिः क्रियाद्वारा भवति। अतः एतेषाम् अनित्यत्वम् अस्ति। अनित्यत्वम् अस्ति इत्युक्ते परमपुरुषार्थ अभावः अस्ति एतेषु इति वक्तुं शक्यते। तर्हि प्रश्नः अस्ति, मोक्षः अपि क्रियाद्वारा प्राप्यते किल? मोक्षः ज्ञानद्वारा प्राप्यते। तर्हि अत्र किञ्चित् इतोपि ऊर्ध्वं विचारः कर्तुं शक्यते कि ज्ञानमपि केचन अग्रे अत्र नास्ति, किन्तु ब्रह्मसूत्रभाष्ये आगच्छति आचार्य प्रथमवर्षे। ज्ञानमपि क्रिया अस्ति किल? शारीरिकी क्रिया नास्ति, मानसिकी क्रिया अस्ति। ज्ञानं मानसिकी क्रिया अस्ति। तादृशः विचारः तस्मिन् ग्रन्थे अस्ति। अतः कालान्तरे तद् विचारयितुं शक्यते। उपरि उपरि एवं कोटयः सन्ति। तत्र भाष्यकारेण एवं निराकरणं कृतमस्ति कि वस्तुतः ज्ञानं तत्र मानसी क्रिया नास्ति इति साधितमस्ति। अतः प्रत्यक्षेण, अतः एतेषां त्रयाणाम् अनित्यत्वं स्वयं प्रत्यक्षेण एव ज्ञायते। श्रुतिरपि एतेषां त्रयाणां धर्मादिकामानाम् अनित्यत्वं वदति। श्रुतिरपि वदति। का श्रुतिः? तद्यथेह कर्मचितो लोकः क्षीयत एवमेवामुत्र पुण्यचितो लोकः क्षीयते तत् यथा इह। तद्यथेह इत्युक्ते तत् यथा इह कर्मचितः लोकः क्षीयते। कि इह नाम अस्मिन् लोके, अस्मिन् संसारे वयं पश्यामः, प्रत्यक्षेण पश्यामः। किं पश्यामः? कि यथा कर्मचितः लोकः क्षीयते। कि कर्मद्वारा प्राप्तः यः लोकः, लोको नाम अत्र विषयः, कर्मद्वारा प्राप्ताः ये विषयाः सन्ति ते विषयाः क्षीयन्ते, नश्यन्ति, नित्याः न भवन्ति। ते विषयाः प्राप्यन्ते, अस्माभिः तेषां विषयाणाम् उपभोगः क्रियते, अनन्तरं कालान्तरे ते विषयाः नश्यन्ति। एवमेव कि यथा अस्मिन् लोके एवम् अस्ति, यथा अस्मिन् लोके नाम कर्मद्वारा प्राप्तः विषयः नश्यति, एवमेव अमुत्र इत्युक्ते परलोके कि ये एवं चिन्तयन्ति अस्माभिः यागादिकं कृत्वा पुण्यम् आसाद्य स्वर्गादिलोकानां प्राप्तिः क्रियते, तर्हि स्वर्गलोके देवत्वं प्राप्यते, तर्हि देवत्वं नाम अमरत्वं वर्तते, तत्र तु नित्यत्वम् अस्ति, तर्हि उच्यते तदपि नित्यं नास्ति। एवमेव अमूत्र परलोके पुण्यचितः लोकः, पुण्यद्वारा प्राप्ताः ये विषयाः सन्ति, स्वर्गादि ये विषयाः सन्ति अथवा स्वर्गादीयः विषयः अस्ति, सोऽपि क्षीयते, तस्यापि नाशः भवत्येव। स्वर्गादि लोकानामपि स्वर्गादि विषयाणामपि नाशः भवत्येव।
है ना, इत्यादि श्रुत्या च अनित्यत्व अवगमात्, इत्यादि श्रुत्या अनित्यत्वम अवगम्यते, केषां धर्मार्थ कामानाम् अनित्यत्वम अवगम्यते। अतः धर्मार्थ कामाः अनित्याः पुरुषार्थाः, मोक्षः नित्यः पुरुषार्थः इति आगतम्। मोक्षः नित्यः पुरुषार्थः, अतः मोक्षः परम पुरुषार्थः। अतः इदानीं केचन पुरुषार्थाः अनित्याः सन्ति, एकः नित्यः अस्ति, तर्हि जनानां प्रवृत्तिः कुत्र भविष्यति? अनित्य पुरुषार्थं प्राप्तुं वा नित्यं पुरुषार्थं प्राप्तुं जनानां प्रवृत्तिः भवति? नित्यं पुरुषार्थं प्राप्तुम् एव जनानां प्रवृत्तिः, तत्रैव प्रवृत्तिः भवति, है ना। अतः मोक्षः नित्यः अस्ति, अतः मोक्षं प्राप्तुं जनानां प्रवृत्तिः भवति। तर्हि प्रश्नः अस्ति, मोक्षस्य प्राप्तिः केन उपायेन भवितुमर्हति? तर्हि ग्रन्थकारः वदति, स च ब्रह्मज्ञानात्। स इत्युक्ते मोक्षः, स च मोक्षः ब्रह्मज्ञानात्। मोक्षस्य उपायः, मोक्षस्य साधनं केवलम् एकमेव अस्ति, ज्ञानं, है ना। किं ज्ञानं? ब्रह्मज्ञानम्। अतः स च मोक्षः ब्रह्मज्ञानात्, ब्रह्मज्ञानात् प्राप्यते। इति शब्द है ना, वो यहाँ हेतु अर्थ में है। इति हेतु हो, इस कारण से, इस हेतु से, है ना। इति हेतु हो, है ना। अस्मिन् ग्रंथे किम निरूप्यते? ब्रह्म तज्ज्ञानं तत्प्रमाणं च सप्रपंचं निरूप्यते। अतः एतस्मिन् ग्रंथे ब्रह्मपि निरूप्यते। नाम किं ब्रह्म अस्ति, ब्रह्मणः लक्षणं किम् अस्ति, स्वरूपलक्षणं किं, तटस्थलक्षणं किं, तत्सर्वम् एतस्मिन् ग्रन्थे निरूप्यते। नाम ब्रह्मपि एतस्य ग्रन्थस्य विषयः वर्तते। तज्ज्ञानं तत्पदेन ब्रह्मग्राह्यम्, अतः तज्ज्ञानं नाम ब्रह्मज्ञानं। ब्रह्मज्ञानं किम् अस्ति? येन ब्रह्मज्ञानेन मोक्षस्य प्राप्तिः भवति, तद् ब्रह्मज्ञानं किम् अस्ति? तदपि अस्माभिः निरूप्यते। अतः ब्रह्मज्ञानमपि एतस्मिन् ग्रन्थे निरूप्यते, है ना। अनन्तरं तत् प्रमाणम्, अनन्तरं ब्रह्म अस्ति, तस्मिन् विषये प्रमाणं किम् अस्ति? तत् प्रमाणमपि निरूप्यते। अतः तत् प्रमाणं च सप्रपंचं, सप्रपंचं नाम विवरणसहितं, प्रपंचो नाम अत्र विस्तारः, है ना। अतः सप्रपंचं विवरणपूर्वकं, विस्तारसहितं, विस्तारपूर्वकं, सपरिकरम् अत्र एतद्त्रयमपि निरूप्यते। अवगतम्? इदानीम् एवं रूपेण ग्रन्थकारेण मोक्षस्य परमपुरुषार्थत्वम् अत्र उक्तं। ततः परम् एतस्य ग्रन्थस्य विषयः कः, स विषयः अपि अत्र उक्तः वर्तते। इदानीं पश्यतु, ग्रन्थस्य विषयः कः अस्ति? ब्रह्म, ब्रह्मज्ञानं, ब्रह्मविषयकप्रमाणम्, एते त्रयः विषयाः सन्ति अत्र एतस्य ग्रन्थस्य। इदानीं ग्रन्थकारेण एतेषां विषयाणां क्रमः कः दत्तः? आदौ ब्रह्म इति उक्तं, ततः परं तज्ज्ञानं, ततः परं तत् प्रमाणम् इति उक्तम्। इदानीं ग्रन्थकारः उद्देशक्रमे यथा निरूपणं कृतवान्, तत्र सर्वादौ प्रमाणस्य निरूपणं करोति। ग्रन्थकारः प्रमाणस्य निरूपणं करोति, न तु ब्रह्मणः अथवा ब्रह्मज्ञानस्य आदौ निरूपणं न करोति। कस्य निरूपणं करोति? प्रमाणस्य। कथं? तत्र प्रमाकरणं प्रमाणम् अस्ति। आदौ तर्हि एवं प्रश्नः भवितुमर्हति एकः, भवान् विचारयतु। आदौ ब्रह्मणः निरूपणं किमर्थं न कृतं, प्रमाणस्य किमर्थम्? प्रमाणेनैव ब्रह्मणः ज्ञानं भवितुमर्हति, ततः परं ब्रह्मज्ञानात्, ब्रह्म इत्युक्ते मोक्षस्य प्राप्तिः भवितुमर्हति। अतः आदौ प्रमाणस्य निरूपणं, उक्तं हि लक्षणप्रमाणाभ्यां वस्तुसिद्धिः इति कश्चन न्यायः अपि वर्तते न। अतः तदस्ति किल, न हि लक्षणप्रमाणाभ्यां विना वस्तुसिद्धिः। सांख्यकारिकायामपि प्रमेयसिद्धिः प्रमाणाद्धि, प्रमेयस्य सिद्धिः प्रमाणात् भवति। मीमांसादर्शनेपि श्लोकवार्तिके प्राप्यते मानाधीना मेयसिद्धिः, मानाधीना मेयसिद्धिः। मानम् इत्युक्ते प्रमाणं, मेय नाम प्रमेयः,
अतः प्रमेयस्य सिद्धिः मानाधीना भवति, प्रमाणाधीना भवति। आदौ प्रमाणं सिद्धं भवति, ततः परं प्रमेयस्य सिद्धिः भवितुम् अर्हति। अतः ग्रन्थकारः अत्रापि आदौ सर्वादौ प्रमाणस्य निरूपणं करोति। किं लक्षणमस्ति तर्हि किं नाम प्रमाणम्? अत्यन्तं प्रसिद्धं लक्षणमस्ति प्रमाणस्य, प्रमाकरणं प्रमाणं। तथैव अस्ति किल? तर्कसङ्ग्रहेऽपि तथैव अस्ति। का नाम प्रमा? कीदृशं ज्ञानं? सर्वव्यवहारहेतुर्बुद्धिर्ज्ञानम् इति किमपि एकं वाक्यम् अस्ति। बुद्धिरपि एकं नाम बुद्धि अथवा ज्ञानं न्यायदर्शने एकमेव अस्ति। साङ्ख्यदर्शने ज्ञानं भिन्नमस्ति, बुद्धिः भिन्ना वर्तते। न्यायदर्शने उभयमपि एकमेव अस्ति। अतः बुद्धिः अथवा ज्ञानमपि एकः गुणः वर्तते। तज्ज्ञानं द्विविधं, यथार्थ अयथार्थभेदेन, है ना। ज्ञानम् आदौ एव उक्तं, ज्ञानं द्विविधम्, अनुभवः स्मृतिश्च, अनुभवः स्मृतिश्च, पुनः द्विविधः, है ना। अनुभवः अपि द्विविधः, यथार्थानुभवः अयथार्थानुभवः। यः यथार्थानुभवः अस्ति स एव यथार्थानुभवः प्रमा इति उच्यते। स च यथार्थानुभवः न्यायदर्शने कतिविधः? चतुर्विधः, है ना। प्रत्यक्ष, अनुमिति, उपमिति, शाब्दभेदात् चतुर्विधः यथार्थ अनुभवः अस्ति, है ना। अतः प्रमा इत्युक्ते यथार्थज्ञानम् इति सामान्यरूपेण, है ना। तादृश यथार्थज्ञानस्य इत्युक्ते प्रमायाः करणं, करणम् इत्युक्ते किं नाम करणं? करणम् इत्युक्ते प्रकृष्टं साधनं, तर्कभाषायाम् अस्ति। असाधारणकारणं करणम्, असाधारणं कारणं करणं। तत्र किञ्चित् व्याख्यायां पुनः परिष्क्रियते, व्यापारवत् असाधारणं कारणं करणं। किं लक्षणं? व्यापारवत् असाधारणं कारणं करणं, है ना। कस्यापि कार्यस्य बहूनि कारणानि भवन्ति, तेषु बहुषु कारणेषु यत् कारणम् असाधारणं भवति, तादृशम् असाधारणं कारणं यस्मिन् च असाधारणकारणे कश्चन व्यापारः भवति, एतादृशम् असाधारणं कारणं करणम् इति। तद्वदेव अत्रापि पश्यतु इदानीं, प्रमां प्रति यद् असाधारणं कारणं भवति तदेव करणम् इति उच्यते, प्रमाकरणम् इति उच्यते, है ना। एतादृशं प्रमाकरणं यद् भवति तदेव प्रमाणम् उच्यते, तदेव प्रमाणं भवितुम् अर्हति। अतः अस्माकं चक्षुरादिकम् एतानि यानि सन्ति, इन्द्रियाणि सन्ति, तानि प्रमाणानि सन्ति। तत्र पुस्तकम् अस्ति इत्यत्र किं प्रमाणमस्ति? प्रत्यक्षप्रमाणमस्ति। प्रत्यक्षप्रमाणेपि चाक्षुषप्रत्यक्षमस्ति। अतः प्रमाणस्य व्यवहारः, यतोहि तत्र पुस्तकमस्ति इत्यत्र बहूनि कारणानि सन्ति। पुस्तकमपि कारणमस्ति, प्रकाशः अपि कारणमस्ति, नेत्रम् इन्द्रियमपि कारणमस्ति, इन्द्रियस्य पुस्तकेन सह यः सन्निकर्षः वर्तते सोऽपि कारणमस्ति। बहूनि कारणानि सन्ति। तथापि एतेषु बहुषु कारणेषु असाधारणं कारणं किम् अस्ति? चक्षुषः विषयेण सह संयोगः, चक्षुरिन्द्रिय संयोगः, तदेव असाधारणं कारणमस्ति। तदेव तत्र प्रमाणमिति उच्यते एव। इदानीम् उच्यते तत्र इत्युक्ते एतादृशं यद् प्रमाकरणं प्रमाणमस्ति, तत्र प्रमात्वम् इत्युक्ते किम् इत्युक्ते का नाम प्रमा तदुच्यते। स्मृतिव्यावृत्तं प्रमात्वं, स्मृतिव्यावृत्तं, व्यावृत्तं नाम भिन्नत्वं, स्मृति भिन्नं यद् ज्ञानमस्ति तत्सर्वमपि प्रमा, सर्वमपि प्रमात्मकम् इति एकं लक्षणं यदि क्रियते तर्हि प्रमायाः लक्षणं किम् आगच्छति? अनधिगत अबाधित विषयज्ञानत्वं। किं लक्षणम् आगतम्? अनधिगत अबाधित विषयज्ञानत्वम् इत्युक्ते विषयस्य ज्ञानं, विषयज्ञानत्वम् इत्युक्ते विषयस्य ज्ञानं। कीदृशस्य विषयस्य ज्ञानं? अबाधित विषयस्य ज्ञानं, यस्य विषयस्य ज्ञानं बाधितं न भवति,
तर्हि बाधितं कुत्र भवति? तर्हि एवं चिन्तयतु, कुत्रचित् रज्जुः अस्ति, तां रज्जुं दृष्ट्वा आदौ ज्ञानं जातम्, अयं सर्पः इति प्रथमं ज्ञानं जातम्। अनन्तरं पुनः तत्र अग्रे गतः, अनन्तरं यथार्थज्ञानं जातं, नायं सर्पः किन्तु रज्जुः इति द्वितीयं ज्ञानं जातं। तर्हि अनेन द्वितीयज्ञानेन प्रथमं यद् ज्ञानमस्ति तद् ज्ञानं बाध्यते अथवा न बाध्यते? बाध्यते। प्रथमज्ञानस्य बाधः भवति। द्वितीयज्ञानस्य बाधः भवति वा? अयं सर्पः नास्ति, न इयं रज्जुः नास्ति, किन्तु अन्यत् किमपि अस्ति इति बाधः भवति वा? न भवति। अतः यस्य विषयस्य ज्ञानं न बाध्यते, तादृशविषयस्य यद् ज्ञानं भवति तत् अबाधितं विषयस्य अबाधितं ज्ञानं प्रमा भवितुम् अर्हति। किन्तु इतोपि एकं विशेषणम् अवशिष्यते। किमस्ति तद् विशेषणम्? अधिगतः इत्युक्ते ज्ञातः, अनधिगतः इत्युक्ते अज्ञातः। इत्युक्ते यस्य विषयस्य ज्ञानं प्रमाणव्यापारात् पूर्वं न ज्ञातमासीत्, अधिगतं न आसीत्, अनधिगतम् एव आसीत्, तादृशस्य विषयस्य यत् अनधिगतम् अबाधितं च ज्ञानमस्ति तदेव ज्ञानं प्रमा इति उच्यते। अतः प्रमायाः लक्षणम् आगतम् अनधिगत अबाधित विषयज्ञानत्वम्। इदानीं किम् अस्ति? किञ्चिदेवं विचारणीयमस्ति। ये दार्शनिकेषु मतद्वयमस्ति प्रमाविषये। केचन दार्शनिकाः प्रमा इत्युक्ते यथार्थज्ञानम्, अनुभवः अपि प्रमा, यथार्थ अनुभवः अपि प्रमा अस्ति। अनन्तरं कदाचित् स्मृतिः या भवति, स्मरणं भवति, स्मरणमपि द्विविधमस्ति, तर्कसङ्ग्रहे उक्तम् एव अस्ति, यथार्थम् अयथार्थं। कदाचित् यथार्थस्मरणं भवति, कदाचित् अयथार्थस्मरणं भवति। अतः कतिपयाः दार्शनिकाः यथार्थं स्मरणं यद् अस्ति तद् प्रमा अस्ति इति अङ्गीकुर्वन्ति। नाम स्मृतेः अपि प्रमात्वं केचन अङ्गीकुर्वन्ति, केचन स्मृतेः प्रमात्वं न अङ्गीकुर्वन्ति। अतः येषां मते स्मृतिः प्रमा इति स्वीक्रियते, तेषां मते प्रमायाः लक्षणं भवति। येषां मते स्मृतिः प्रमा नास्ति, येषां मते स्मृतिः प्रमा नास्ति, तेषां मते प्रमायाः लक्षणं भवति अनधिगत अबाधित विषयज्ञानत्वम्। येषां मते तु स्मृतिः प्रमा अस्ति, अनुभवः तु प्रमा अस्ति, यथार्थ अनुभवः तु प्रमा अस्ति, स्मृतिरपि प्रमा अस्ति, तेषां मते प्रमायाः लक्षणे अनधिगत इति पदं न भवति। तर्हि किं लक्षणम् आगच्छति? स्मृतिसाधारणं तु अबाधित विषयज्ञानत्वम्, अबाधित विषयज्ञानत्वम्, एतावदेव लक्षणम् आगच्छति। किन्तु वेदान्तमते एतद् अनधिगत अबाधित विषयज्ञानत्वम् एतद् प्रमायाः लक्षणम् अङ्गीक्रियते। भवतु तर्हि अद्य एतावदेव।